ॐ सर्वेभ्यो पितृदेवताभ्यो नमः। अथ श्रीपितृस्तोत्रम्। अर्चितानाममूर्तानां पित्राणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनं च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄन् सुहृदावपि। नक्षत्राणां ग्रहाणां च वायुरग्न्योर्भयसस्तथां द्यावा पृथिवी व्योम तथा नमस्यामि कृताञ्जलिः। देवऋषीणां जनित्रीश्च सर्वलोकान् नमस्कृतान् अक्षप्य यस्य सदा दातन् नमस्येऽहं कृताञ्जलिः। प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरे भयः सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्ता लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरस्तथान् नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपाश्च तथैव्यान् नमस्यामि पितॄनहम्। अग्निसोममयं विश्वं यत एदस्य सतः ये तु तेजासि ये चैते सोमसूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलो योगेभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधा भुजा। ॐ सर्वेभ्यो पितृदेवताभ्यो नमः। अथ श्रीपितृस्तोत्रम्। अर्चितानाममूर्तानां पित्राणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनं च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄन् सुहृदावपि। नक्षत्राणां ग्रहाणां च वायुरग्न्योर्भयसस्तथां द्यावा पृथिवी व्योम तथा नमस्यामि कृताञ्जलिः। देवऋषीणां जनित्रीश्च सर्वलोकान् नमस्कृतान् अक्षप्य यस्य सदा दातन् नमस्येऽहं कृताञ्जलिः। प्रजापते कश्यपाय
सोमाय वरुणाय च योगेश्वरेभ्यः सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्ता लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरस्तथान् नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपाश्च तथैव्यान् नमस्यामि पितॄनहम् अग्निसोममयं विश्वं यत एदस्य सतः ये तु तेजासि ये चैते सोमसूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलो योगेभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधा भुजा। ओम सर्वेभ्यो पितृदेवताभ्यो नमः। अथ श्री पितृस्तोत्रम्। अर्चितानाममूर्तानां पित्राणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनं च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मनवादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄन् सुदधावपि नक्षत्राणां ग्रहाणां च वायुरग्न्योर्भयसस्तथां द्यावा पृथिवी व्योम तथा नमस्यामि कृताञ्जलिः। देवऋषीणां जनित्रीश्च सर्वलोकान् नमस्कृतान् अक्षप्य यस्य सदा दातन् नमस्येऽहं कृताञ्जलिः। प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यः सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्ता लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरस्तथान् नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपाश्च तथैव्यान् नमस्यामि पितॄनहम् अग्निसोममयं विश्वं यत एदस्य सतः ये तु तेजासि ये चैते सोमसूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलो योगेभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधा भुजा। ओम सर्वेभ्यो पितृदेवताभ्यो नमः।
अथ श्रीपितृस्तोत्रम् अर्चितानाममूर्तानां पित्राणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनं च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄन् सुहृदावपि नक्षत्राणां ग्रहाणां च वायुरग्न्योर्भयसस्तथां द्यावा पृथिवी व्योम तथा नमस्यामि कृताञ्जलिः देवऋषीणां जनित्रीश्च सर्वलोकान् नमस्कृतान् अक्षप्ययस्य सदा दातन् नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरे भयः सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्ता लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरस्तथान् नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपाश्च तथैव्यान् नमस्यामि पितॄनहम् अग्निसोममयं विश्वं यत एदस्य सतः ये तु तेजासि ये चैते सोमसूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलो योगेभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधा भुजा। ॐ सर्वेभ्यो पितृदेवताभ्यो नमः। अथ श्रीपितृस्तोत्रम् अर्चितानाममूर्तानां पित्राणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनं च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄन् सुहृदावपि नक्षत्राणां ग्रहाणां च वायुरग्न्योर्भयसस्तथां द्यावा पृथिवी व्योम तथा नमस्यामि कृताञ्जलिः देवऋषीणां जनित्रीश्च सर्वलोकान् नमस्कृतान् अक्षप्ययस्य सदा दातन् नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च
योगेश्वरेभ्यः सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्ता लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरस्तथान् नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपाश्च तथैव्यान् नमस्यामि पितॄनहम् अग्निसोममयं विश्वं यत एदस्य सतः ये तु तेजासि ये चैते सोमसूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलो योगेभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधा भुजा। ओम सर्वेभ्यो पितृदेवताभ्यो नमः। अथ श्री पितृस्तोत्रम्। अर्चितानाममूर्तानां पित्राणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनं च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मनवादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄन् सुदधावपि नक्षत्राणां ग्रहाणां च वायुरग्न्योर्भयसस्तथां द्यावा पृथिवी व्योम तथा नमस्यामि कृताञ्जलिः देवऋषीणां जनित्रीश्च सर्वलोकान् नमस्कृतान् अक्षप्य यस्य सदा दातन् नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यः सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्ता लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरस्तथान् नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपाश्च तथैव्यान् नमस्यामि पितॄनहम् अग्निसोममयं विश्वं यत एदस्य सतः ये तु तेजासि ये चैते सोमसूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलो योगेभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधा भुजा। ओम सर्वेभ्यो पितृदेवताभ्यो नमः। अथ श्री पितृस्तोत्रम्।
अर्चितानाममूर्तानां पित्राणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनं च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄन् सुहृदावपि नक्षत्राणां ग्रहाणां च वायुरग्न्योर्भयसस्तथां द्यावा पृथिवी व्योम तथा नमस्यामि कृताञ्जलिः देवऋषीणां जनित्रीश्च सर्वलोकान् नमस्कृतान् अक्षप्य यस्य सदा दातन् नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरे भयः सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्ता लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरस्तथान् नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपाश्च तथैव्यान् नमस्यामि पितॄनहम् अग्निसोममयं विश्वं यत एदस्य सतः ये तु तेजासि ये चैते सोमसूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलो योगेभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधा भुजा। ॐ सर्वेभ्यो पितृदेवताभ्यो नमः। अथ श्रीपितृस्तोत्रम् अर्चितानाममूर्तानां पित्राणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनं च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄन् सुहृदावपि नक्षत्राणां ग्रहाणां च वायुरग्न्योर्भयसस्तथां द्यावा पृथिवी व्योम तथा नमस्यामि कृताञ्जलिः देवऋषीणां जनित्रीश्च सर्वलोकान् नमस्कृतान् अक्षप्य यस्य सदा दातन् नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरे भयः सदा नमस्यामि कृताञ्जलिः
नमो गणेभ्यः सप्तभ्यस्ता लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरस्तथान् नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपाश्च तथैव्यान् नमस्यामि पितॄनहम् अग्निसोममयं विश्वं यत एदस्य सतः ये तु तेजासि ये चैते सोमसूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलो योगेभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधा भुजा।